युद्धस्य त्रयोदशतमदिवसे अर्जुनः एकाकी दुर्योधनस्य सेनया सह युद्धं कुर्वन् आसीत्। तदा एव द्रोणाचार्यः कौरवसेनायाः व्यूहरचनां कृतवान्। तद्व्यूहस्य नामधेयं चक्रव्यूह आसीत्। तद्भेदनस्य कला अर्जुनः तथा प्रद्युम्नौ जानन्तौ स्तः। आम्, अभिमन्युः जानन् आसीत्, परन्तु बहिः कथम् आगन्तव्यं तत् अभिमन्युः न जानन् आसीत्। सर्वेपि किं कर्तव्यमूढाः जाताः। तदा एव अभिमन्युः आगत्य उक्तवान्, अहं तं व्यूहं भेदिष्यामि, चिन्ता मास्तु। युधिष्ठिरः एतत् श्रुत्वा स्तब्धः जातः। स उक्तवान्, कौरवसेनायां शूराः सैनिकाः सन्ति, तदपि एकः न, 7 सन्ति। अभिमन्युः उक्तवान्, तर्हि किं जातम्? मह्यं मरणस्य किमपि भयः नास्ति। युधिष्ठिरः बहुवारम् अकथयत्, किन्तु अभिमन्योः सङ्कल्पः दृढः आसीत्। अभिमन्युः उक्तवान्, मह्यम् आशीर्वादान् यच्छतु। अभिमन्युः स्वस्य पितृव्यं नमस्कारं कृतवान् तथा शस्त्रान् गृहीतवान्। अधुना अग्रे युद्धे किं भविष्यति तद् वयम् अनन्तरं पश्यामः। नमो नमः।